नमो नमो बान्धवाः सिद्धान्तकौमुद्याः द्वादिप्रकरण पाठे सर्वेषां स्वागतमस्ति। अद्य त्रयोविंशत्यधिकशततमः पाठः प्रारभ्यते। विगते पाठे ङीफलाभिसरणे इति धातुम् आरभ्य श्वल श्वल्ल आशु गमने इति पर्यन्तं पञ्चत्रिंशतः धातूनां रूपाणि प्रतिलकारम् एकैकं निगदितानि। ततः अग्रे अद्य पाठः आरभ्यते। तथा ही धातुरस्ति खोल्द्रि खोररि गति प्रतिघाते। गति प्रतिघाते प्रतिबंधे अवरोधे वा एतौ धातुस्तः उभावपि धातु रिदितौ स्तः तस्य फलं चङ्परेणौ उपधाहरस्व निषेधः। तत्र खोल धातोः रूपाणि लटि खोलति, लिटि चुखोल चुखोलतु चुखोलु, लुटि खोलिता, दृटि खोलिष्यति, लोटि खोलतु, लङि अखोलत, विधिलिङि खोलेत, आशीर्लिङि खोल्यात्, लुङि अखोलीत, लृङि अखोलिष्यत्। एवमेव खोर धातोः रूपाणि लटि खोरति, लिटि चुखोरा चुखोरतु चुखोरुः, लुटि खोरिता, लृटि खोरिष्यति, लोटि खोरतु, लङि अखोरत, विधिलिङि खोरेत, आशीर्लिङि खोर्यात्, लुङि अखोरीत, लृङि अखोरिष्यत्। लटि एकैकं रूपं उक्तमस्ति खोलति खोरति। अग्रे धोररि गति चातुर्ये धातुः अस्ति। गति चातुर्यं गति चातुर्य शब्देन अत्र अश्वानां गति विशेषः उच्यते। धोरितकम् अश्वानां गति विशेषः। तत्र अश्व गति विशेषे अर्थे अयं धातुः वर्तते। रूपाणि लटि धोरति, लिटि दुधोरा दुधोरतुः दुधोरुः, लुटि धोरिता, लृटि धोरिष्यति, लोटि धोरतु, लङि अधोरत, विधिलिङि धोरेत, आशीर्लिङि धोर्यात्, लुङि अधोरीत, लृङि अधोरिष्यत्। अग्रे सर छद्म गतौ, छद्मना गतिः छद्म गतिः, छद्मना कपटेन या गतिः, गतिशब्देन व्यवहारः अपि अवगन्तुं शक्यते। कपट व्यवहारे अपि प्रयोक्तुं शक्यते अयं धातुः। तस्य लटि सरति, लिटि तत्सार, तत्सार तत्सरतुः तत्सरुः, लुटि सरिता, लृटि सरिष्यति, लोटि सरतु, लङि अत्सरत्, विधिलिङि सरेत्, आशीर्लिङि सर्यात्, लुङि अत्सारीत्। अत्र अतः समीपवर्ती रेफः अस्ति, तदन्तम् अङ्गम् अस्ति। सर इति तस्य उपधायाः अकारस्य वृद्धिर्भवति नित्यम्। अतो हलादेर्लघोः इति प्राप्तां विकल्प वृद्धिं बाधित्वा अतोल्रान्तस्य इत्यनेन नित्यं वृद्धिः।
अतः अत्सारीत इति एक विधम एव रूपम। लृङि अत्सरिष्यत्। अग्रे कुमार हूर्छने, हूर्छनम कौटिल्यम, हूर्छा कौटिल्य, कौटिल्यम कुटिल व्यवहारः, तत्र वर्तते कुमार धातु। लटि कुमारति, लिटि चकुमार चकुमारतु चकुमरुः, लुटि कुमारिता, लृटि कुमारिष्यति, लोटि कुमारतु, लङि अकुमारत, विधिलिंगी कुमारेत, आशीर्लिंगी कुमारियात, लुङि अकुमारित, लृङि अकुमारिष्यत। ततः परम अभ्र वभ्र मभ्र चर गत्यर्थाः चत्वारः धातवः सन्ति गतौ अर्थे। तत्र प्रथमम् अभ्र धातोः रूपाणि लटि अभ्रति, लिटि आनभ्र, अभ्र इत्यस्य द्वित्वे अभ्र अभ्र हलादिशेषे अभ्र धातुः द्विहल् वर्तते, अतः अत आदेः इत्यनेन अभ्यासस्य अकारस्य दीर्घं कृत्वा ततः परस्य तस्मान्नुट् द्विहलः इति सूत्रेण नुडागमो भवति। नुटि आ न अभ्र सम्मेलने नलासः आनभ्र आनभ्र आनभ्रतु आनभ्रुः इत्यादीनि रूपाणि भवन्ति। लुटि अभ्रिता, लृटि अभ्रिष्यति, लोटि अभ्रतु, लङि आडागमे आटश्च इति वृद्धौ आभ्रीत, विधिलिंगी अभ्रेत, आशीर्लिंगी अभ्र्यात, लुङि आभ्रीत, आडागमे आटश्च इति वृद्धौ। अत्र अतोल्रान्तस्य इति न प्रवर्तते, यतोहि अत्र अकार समीपवर्ती लकारो नास्ति, मध्ये भकारः व्यवधानम् अस्ति। यथा अलधातौ, यथा कुमार धातौ अकारात् अव्यवहितपरः लकारः रेफो वा वर्तते, तथा अत्र नास्ति। अतः अत्र अतोल्रान्तस्य इति सूत्रं न प्रवर्तते, वृद्धिर् न भवति। यद्यपि वृद्धौ शत्याम् अपि तदेव रूपं स्यात्, आभ्रीत वृद्ध्यभावे अपि तदेव रूपं भवति, आडागमे आटश्च इति वृद्ध्या आभ्रीत, तथापि वृद्ध्यभाव फलं प्रत्यक्षं भविष्यति मांग प्रयोगे, न मांग योगे इति आडागम निषेधे मा भवान् अभ्रीत इति रूपं भवति। यदि वृद्धि स्यात् तदा मा भवान् आभ्रीत इति रूपं स्यात्, वृद्ध्यभावे मा भवान् अभ्रीत इति भवति। उक्तं च ग्रंथकृता अभ्रति लटि आनभ्र लिटि मा भवान् अभ्रीत, अतोल्रान्तस्य इति वृद्ध्यभावं दर्शयितुं मांग पूर्वकस्य प्रयोगः कृतः। उक्तं च मा भवान् अभ्रीत इत्यत्र वृद्धिः कथं न इति शङ्कायाः समाधानम् अपि कृतम्। अंगान्त्यरेफस्य अतः समीपत्वाभावात् न वृद्धिः। अत्र रेफान्तम् अंगम तु वर्तते, अभ्र इति अंगम रेफान्तम् अस्ति, परन्तु अंगान्त्यो यो रेफः सः अकार समीपवर्ती नास्ति, मध्ये भकारेण व्यवधानात्। अतः अंगान्त्यरेफस्य अतः समीपत्वाभावात् न वृद्धिः, अतोल्रान्तस्य इति सूत्रेण वृद्धिर्न भवति, अतः अभ्रीत इत्येव रूपं भवति। अतो हलादिर्लघो इति सूत्रमपि न प्रवर्तते,
कुतः अयं धातुः हलादिर्नास्ति अजादिरस्ति। भदब्रज हलन्तस्याचः इत्यनेनापि वृद्धिर्न भवति। कुतः नेति इति सूत्रेण तन्निषेधात्। अतः अभ्रीत इत्येव रूपं भवति। तर्हि लुङि आभ्रीत लिङि आभ्रिष्यत् इति रूपम्। अग्रे वभ्र धातुः अस्ति, तस्य लटि वभ्रति, लिटि ववभ्र, लुटि वभ्रिता, लृटि वभ्रिष्यति, लोटि वभ्रतु, लङि अवभ्रत, विधिलिङि वभ्रेत, आशीर्लिङि वभ्रयात्, लुङि लुङि अवभ्रीत। अत्रापि अतोलरान्तस्य इति न प्रवर्तते। अवभ्रीत लृङि अवभ्रिष्यत्। एवमेव मभ्र धातोः लटि मभ्रति, लिटि ममभ्र, लुटि मभ्रिता, लृटि मभ्रिष्यति, लोटि मभ्रतु, लङि अमभ्रत, विधिलिङि मभ्रेत, आशीर्लिङि मभ्रयात्, लुङि अमभ्रीत, लृङि अमभ्रिष्यत्। ततः परं चर धातुः अस्ति, चरतिर्भक्षणेऽपि इति उक्तम्। अयं धातुः गतौ अपि अर्थे वर्तते, भक्षणे अपि अर्थे वर्तते। चरति अर्थात भक्षयति। चर धातोः रूपाणि लटि चरति, लिटि चचार चेरतु चेरुः, एत्वाभ्यास लोपो भवतः। यद्यपि चकारस्य अभ्यासे चर्च इति चर्त्वं भवति, परं चर्त्वं चकार एव भवति। वैरूप्य संपादकः आदेशो नास्ति। लुटि चरिता, लिटि चरिष्यति, लोटि चरतु, लङि अचरत्, विधिलिङि चरेत्, आशीर्लिङि चरयात्, लुङि लुङि अचारीत्। अत्र अकार समीपवर्ती रेफः अस्ति, तदन्तम् अङ्गम् अस्ति। अतः अतोलरान्तस्य इत्यनेन नित्यं वृद्धिः प्रवर्तते। अचारीत् लृङि अचारिष्यात्। पंक्तिस्तु उक्तैव। अग्रे धातुरस्ति ष्ठिबु निरसने। निरसनं नाम मुखान्तर्गत लालायाः बहिः क्षेपणम्। हिंदी भाषायां थूकना इत्युच्यते। तत्र अर्थे ष्ठिबु धातुः वर्तते। लटि रूपं भवति ष्ठीवति। ष्ठिबु क्लमु चमां शिति इति सूत्रम् उक्तम्। तेन शिति परे शित् प्रत्ययः अस्ति शप्, तस्मिन् परे धातोः इकारस्य दीर्घो भवति। उपदेशे इकारः ह्रस्वः अस्ति, तस्य शिति प्रत्यये सार्वधातुकेषु लकारेषु लटि लोटि लङि विधिलिङि ष्ठिबु क्लमु चमां शिति इति सूत्रेण दीर्घे कृते लटि रूपं भवति ष्ठीवति। तद्रूपम् उक्तमस्ति। ष्ठिबु क्लमु इति दीर्घः ष्ठीवति। अस्य धातोः शोपदेश विषये मतद्वयं वर्तते। किम् अयं धातुः शोपदेशः अस्ति नास्ति वा? तत्र मतद्वयं प्रकाशयति ग्रन्थकारः। अस्य द्वितीयस्थकारो वा इति वृत्तिः। वृत्तिकाराः व्याख्यातारः वदन्ति यत् उपदेशावस्थायां ष्ठिबु धातौ द्वितीयो वर्णः थकारः अस्ति इति एकं मतम्।
अपरम मतम अस्ति द्वितीयो वर्णः ठकार एव अस्ति। एकस्मिन् पक्षे उपदेशे षकारात् परः द्वितीयो वर्णः थकारः अस्ति। तस्य थकारस्य षकारयोगेन ष्टुनाष्टुः इति ष्टुत्वेन ठकारादेशे ष्ठिवु इति रूपं दृश्यते इति एकं मतम्। अस्मिन् मते अयं धातुः शोपदेशः, यस्य धात्वादेः शः सः इत्यनेन सकारादेशः प्राप्तो भवति। द्वितीयं मतम् अस्ति नहीं, उपदेशे ठकार एव वर्तते। ष्टुत्वेन ठकारस्य ठकारादेशो नास्ति, अपितु औपदेशिकः एव ठकारः वर्तते। यत्र पक्षे उपदेशे द्वितीयो वर्णः ठकारः तत्र पक्षे अयं धातुः सत्वं नार्हति। यतोहि शोपदेश लक्षणं कृतं वर्तते। केषोपदेशाः? दन्त्याजन्त शादयः एकाचः शोपदेशाः स्युः। कारिका वर्तते नु, शेक सृप सृज स्त्री स्त्यान्ये दन्त्याजन्त सादयः एकाचः शोपदेशाः स्युः। श्वश्क स्विद स्वद स्वंज स्विप स्मिनः स्वप स्मिनः। दन्त्याजन्त सादयः ये एकाचः ते शोपदेशाः। ठकारः अस्ति दन्त्यो वर्णः, तथ दधन तवर्गः दन्त्यः। यदि उपदेशे थकारः तर्हि थकारपरक सादित्वात् अयं शोपदेशः। अतः धात्वादेः शः इत्यनेन मूर्धन्यस्य षकारस्य स्थाने दन्त्यः सकारः आदेशः प्राप्तो भवति, किन्तु वार्तिककृता तत्र सत्वस्य निषेधः कृतो वर्तते। वार्तिकम् आगतम् अस्ति शुभ धातु ष्ठिवु स्वस्कतीनां सत्व प्रतिषेधो वक्तव्यः। अनेन वार्तिकेन ष्ठिवु धातोः प्राप्तस्य सत्वस्य सकारादेशस्य निषेधः कृतः। अतः शोपदेशत्वेपि धात्वादेः शः सः इति सूत्रेण मूर्धन्यस्य षकारस्य स्थाने दन्त्यः सकारः आदेशो न भवति। अतः लटि ष्ठीवति इत्येव रूपं भवति। सत्वस्य आदेशस्य निषेधे मूर्धन्य षकारस्य योगेन थकारस्य ष्टुत्वं ष्टुत्वेन ठकारादेशः तथैव तिष्ठति सर्वेषु प्रयोगेषु। अतः लटि ष्ठीवति इति रूपम्। अयम् एकः पक्षः। द्वितीयः पक्षः अस्ति कि उपदेशे द्वितीयः वर्णः ठकार एव वर्तते, औपदेशिकः एव ठकारः। यदा ठकारः उपदेशे अस्ति तदा स ठकारस्तु दन्त्यो नास्ति, मूर्धन्योऽस्ति। षकारात् परः अच अपि नास्ति, षकारात् परः दन्त्यः अपि नास्ति। अतः दन्त्याजन्त शादित्वाभावात् अयं धातुः शोपदेश एव नास्ति। अस्मिन् पक्षे षकारस्य स्थाने दन्त्य सकारादेशस्य कश्चन प्रसंग एव नास्ति। अतः यथा उपदिष्टः अस्ति ष्ठिव तथैव सर्वत्र लकारेषु भवति। तर्हि शोपदेश पक्षेपि सत्वादेशस्य निषेधः कृतः, तत्रापि ष्ठिव इत्येव रूपं भवति। ठकारोपदेश पक्षेपि सत्वस्य कश्चन प्रसंग एव नास्ति। तर्हि
उभयोः अपि पक्षयोः यदा ष्ठीवति इत्यादि एव रूपं भवति तदा अनयोः पक्षयोः भेदः कः? तत्र भेदः उच्यते लिटि लकारे। यदि उपदेशे थकारः अस्ति तर्हि ष्ठिव इत्यस्य लिटि द्वित्वे कृते ष्ठिव ष्ठिव हलादिशेषं बाधित्वा शरपूर्वाः खयः इत्यनेन थकारस्य शेषो भवति। अवगम्यते? यदि द्वितीयः वर्णः थकारः तर्हि लिटि लकारे अभ्यासे हलादिशेषं बाधित्वा शरपूर्वाः खयः इत्यनेन खयः शेषे कः शिष्यते? ठकारः। स एव उपदेशे वर्तते। ठकारस्तु ष्टुत्वेन जातः अस्ति। तो आदेः षकारस्य निवृत्तौ निमित्तापाये निमित्तिकस्याप्यपायः इति परिभाषया निमित्ते षकारे गते नैमित्तिकः ठकारोऽपि निवर्तते। उपदेशे यः स्थानी वर्तते थकारः स एव आगच्छति। तस्य थकारस्य अभ्यासे चर्च इति चर्त्वेन तकारादेशो भवति। तर्हि रूपं किं जायते? तिष्ठेव। उत्तरखण्डे तु आदेश प्रत्ययो इत्यनेन सकारस्य षत्वम् इति न मंतव्यम, यतोहि सत्वस्य तु निषेधः कृतः अस्ति। अतः षकार एव वर्तते। तिष्ठेव तिष्ठिवतु तिष्ठिवुः इत्यादीनि रूपाणि भवन्ति यदा द्वितीयः वर्णः थकारः इति स्वीक्रियते। यदि तु द्वितीयः वर्णः ठकारः अयमेव पक्षः तदा तु अभ्यासे हलादिशेषं बाधित्वा सर्पूर्वाः खयः इत्यनेन शरः परः यः ठकारः स एव शिष्यते। ठकारस्य चर्त्वे ठकारो भवति तदा रूपं भवति तिष्ठेव। अत्र पक्षभेदेन रूपभेदः। यदि उपदेशे द्वितीयो वर्णः थकारः तदा लिटि रूपाणि भवन्ति तिष्ठेव तिष्ठिवतु तिष्ठिवुः। यदा उपदेशे द्वितीयः वर्णः ठकारः तदा रूपाणि भवन्ति तिष्ठेव तिष्ठिवतु तिष्ठिवुः इत्यादि। तत्रैव भेदः, अन्यत्र भेदो नास्ति। तदेव उक्तं द्वितीयस्थकारष्ठकारो वा इति वृत्तिः पक्षद्वयम् अस्ति। तत्थकारः द्वितीयः इति पक्षे तिष्ठेव तिष्ठिवतु तिष्ठिवुः। द्वितीयः वर्णः ठकारः इति पक्षे लिटि रूपाणि भवन्ति तिष्ठेव तिष्ठिवतु तिष्ठिवुः। लुटि स्थेविता उपधा गुणे, लिटि स्थेविष्यति, लोटि स्थीवतु, लङि अस्थीवत्, विधिलिंगि स्थीवेत्, आशीर्लिंगि स्थीव्यात्। तत्र इकारस्य हलि परे वहन्तो यो धातुः स्थिव धातुः तस्य उपधायाः इकारस्य हलि च इति दीर्घो भवति। उक्तमपि हलि च इति दीर्घः स्थिव्यात्। लुङि अस्थेवीत्, लृङि अस्थेविष्यात्। भवतु। अत्रैव पाठविरामो भवतु। अग्रे जिजये इत्यारभ्य अग्रिमे पाठे पठिष्यामः। ओम शांति शांति शांति।